अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्री रामचंद्र परब्रह्मणे नमो नमः। चूडामणीकृतविदुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीम् अद्य अस्माकं चर्चाविषयः चिन्तनविषयः समवायः। समवायः नाम किं, कः, कथं सिद्ध्यति समवायः, कुत्र वर्तते, तस्य प्रयोजनं किम् इत्यादि विषयाः अद्य चिन्तनीयाः वर्तन्ते। यदा समवायः इत्युक्ते कश्चित् सम्बन्धविशेषः सः एकः नित्यः च भवति। समवायसम्बन्धे अयुतसिद्धयोः सम्बन्धः समवायः इति उक्तम्। अस्माभिः पठितमेव। अयुतसिद्धौ नाम ययोः मध्ये एकम् अविन्यस्यत् अपराश्रितम् एव अवतिष्ठते तौ अयुतसिद्धौ इति अस्माभिः पठितम्। अर्थात् ययोः द्वयोः मध्ये यावत् अन्यतरस्य विनाशः न जायते तावत् अपरस्मिन् आश्रित्य सर्वदा तिष्ठति इति। तयोर्मध्ये समवायसम्बन्धः वर्तते। यदा उदाहरणार्थं पश्यामः, घटः कपालः पटः तन्तुः वर्तते खलु। यावत् पर्यन्तं घटः वर्तते तावत् पर्यन्तं कपालः वर्तते। एवं खलु। घटः उत्पत्तिसमयादारभ्य नष्टपर्यन्तं कपालम् आश्रित्य एव तिष्ठति। कपालात् पृथक् कर्तुं शक्यते वा घटम् इत्युक्ते न शक्यते। अतः तयोर्मध्ये समवायसम्बन्धः। एवमेव वस्त्रं यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं तन्तुरपि तिष्ठत्येव। अतः तत्रापि समवायसम्बन्धः इति स्वीकर्तुं शक्यते एव। एतदेव समवायसम्बन्धः इति। तदेव विश्वनाथपञ्चाननैः कारिकायाम् उक्तम्। घटादीनां कपालादौ द्रव्येषु गुणकर्मणोः तेषु जातेश्च सम्बन्धः समवायः प्रकीर्तितः इति कारिका। घटः अस्ति, कपालः अस्ति, समवायसम्बन्धेन वर्तते खलु अस्माभिः। कपालः अवयवः चेत् घटः अवयवी भवति खलु। तदा अवयविनोः द्रव्येषु एव गुणाः तिष्ठन्ति, क्रिया अपि तिष्ठति खलु, अन्यत्र न तिष्ठन्ति। अतः द्रव्येषु गुणकर्मणोः द्रव्येषु अवयविनोः जातिव्यक्त्योः गुणगुणिनोः क्रियावतोः नित्यद्रव्यविशेषयोश्च तेषु जातेश्च च इत्युक्ते विशेष नित्यद्रव्यविशेषयोः च यः सम्बन्धः सः समवायः। समवायत्वं नित्यसम्बन्धत्वम् इत्युक्ते समवायस्य लक्षणं नित्यसम्बन्धत्वम्। अत्र अस्माकं लक्ष्यं किं? समवायत्वं खलु। तस्य लक्षणं नित्यसम्बन्धत्वम् इति स्वीकर्तुं शक्यते। नित्यश्चासो सम्बन्धश्च इति। सम्बन्धः इत्युक्ते द्वयोर्मध्ये यः वर्तते तत् खलु सम्बन्धम् इति वक्तुं शक्यते। द्वयोः पदार्थयोः अन्वयबोधकः भवति। यदा उदाहरणार्थं दण्डी पुरुषः अस्माभिः स्वीकृतं। दण्डः अस्ति, पुरुषः अस्ति। पुरुषः विशेष्यः, दण्डः प्रकारः। तत् विशिष्टज्ञानं भवति। दण्डी पुरुषः इति वदामः। तयोः मध्ये सम्बन्धः संयोगः इति वदामः वयम्। एवमेव खलु। तदा दण्डी पुरुषः इत्यत्र यदा संयोगसम्बन्धः वर्तते तथैव अवयविनोः जातिव्यक्त्योः गुणगुणिनोः क्रियावतोः नित्यद्रव्यविशेषयोश्च समवायसम्बन्धः वर्तते इति तत्र स्वीकृतमस्ति। यदि समवायत्वं नित्यसम्बन्धत्वम् इति वयं वदामः, अत्र सम्बन्धशब्दः द्वयोः पदार्थयोः अन्वयबोधकः। तदा समवायत्वं यः सम्बन्धः नित्यः इति किमर्थम् उक्तव्यं? सम्बन्धत्वम्। अत्र सम्बन्धत्वं किमर्थम् उक्तम्? अन्यदा तत्र अन्यसम्बन्धाः अपि वर्तन्ते खलु। तेषु अपि व्याप्तिः
स्यात् इति कारणात् तत्र नित्यसम्बन्धत्वम् इति तत्र उक्तम्। यदा नित्यत्वमात्रम् उक्ते आकाशात् नित्यत्वं समवायत्वं नित्यत्वम् इति वदामः। तत्र आकाशात् अतिव्याप्तिः भवति। सम्बन्धत्वं समवायत्वं सम्बन्धत्वमेव वदामः। सम्बन्धमात्रेण संयोगादिसम्बन्धेषु अतिव्याप्तिः। अतः सम्बन्धः कुत्र भवति इति जिज्ञासायां कुत्र कुत्र वर्तते इत्युक्ते तत्र कारिकायां वक्तव्यं। तदा अत्र अनेन संयोगादिभागात् समवाय सिद्धिः समवायः कथं सिद्ध्यते इति यदि दण्डीपदं वयं चिन्तयामः तत्र किम् उक्तं समवायत्वं नित्यसम्बन्धत्वं प्रमाणं तु प्रमाणम् अपेक्षते खलु। प्रमाणं किम् इत्युक्ते नैयायिकाः यदि प्रत्यक्षप्रमाणं नास्ति चेत् अनुमानेन स्वीक्रियन्ते। गुणक्रियादिविशिष्टबुद्धिः इति पक्षः विशेषणविशेषसम्बन्धविषयः इति साध्यं भवति। विशिष्टबुद्धित्वात् एतद् विशिष्टबुद्धित्वात् इति हेतुः भवति। दण्डीपुरुषः इति विशिष्टबुद्धिवत् इति भवति दृष्टान्तः। एतद् अनुमानेन साधयितुं शक्यते। अनेन संयोगादिबाधात् समवायसिद्धिः इति दण्डीपुरुषः इति वदामः वयं। दण्डाविशेषणः पुरुषः विशेषः। दण्डमपि द्रव्यं पुरुषः अपि द्रव्यं। द्वयोर्द्रव्ययोर्मध्ये एव खलु संयोगसम्बन्धः भवति। यदि गुणगुणिनोः वदामः गुणी भवतु द्रव्यं किन्तु गुणः द्रव्यं भवति वा न भवति खलु। क्रियावतोः वदामः क्रियावान् भवितुम् अर्हति किन्तु क्रिया तत्र द्रव्यं भवति वा न भवति। अतः तत्र संयोगसम्बन्धः तु न शक्यते खलु। संयोगसम्बन्धः द्वयोः द्रव्ययोर्मध्ये एव वर्तते इति। पुनः तत्र सम्बन्धः किं यदि संयोगसम्बन्धः नास्ति चेत् कालिकसम्बन्धः वदामः वा इत्युक्ते न। अतः यदा घटरूपयोः वर्तते प्रतीयते तदेव सम्बन्धः आकाशद्योः अपि अस्माकं प्रतीयते। तदेव आत्मनः ज्ञानस्यापि प्रतीयते। गुणप्रकारत्वं द्रव्यविशेषकत्वं सर्वत्र वर्तते। तत्र यदि कालभिन्नः नित्यः पदार्थः आत्मा भवति तत्र तत् अनियोगिताविधया प्रतीयते वा इत्युक्ते न प्रतीयते। अतः तत्र कालिकसम्बन्धः न भवति। संयोगसम्बन्धः न भवति। कालिकसम्बन्धः न भवति। वृत्तिनियामकत्वात् परम्परासम्बन्धः अपि न भवति। यदा परम्परासम्बन्धः वृत्ति अनियामकसम्बन्धः या स्वापेक्षया भिन्नं प्रतियोगिविधया अवगाहते वा इत्युक्ते आम् अवगाहते। अतः तदात्मसम्बन्धः अपि न वर्तते तत्र। अतः कृत्तसम्बन्धानाम् अभावात् एका समवायसिद्धिः तत्र समवायसम्बन्धः सिद्ध्यति। तत्र न च स्वरूपसम्बन्धेन सिद्धसाधनम् अर्थान्तरं वा इति मीमांसकानां मते। यदा मीमांसकाः स्वरूपसम्बन्धमेव स्वीकुर्वन्ति तेषां मते समवायसम्बन्धः नास्ति। तेषां मतानुसारे घटाभावविशिष्टे भूतले घटाभावस्य यदा स्वरूपसम्बन्धः तदैव गन्धगुणविशिष्टायां पृथिव्यां गन्धं स्वरूपसम्बन्धेन तिष्ठति। एवं समवायः नाम स्वरूपात् भिन्नः कश्चित् सम्बन्धः भवत्येव न। अतः यदि समवायः नाम कश्चित् सम्बन्धः स्यात् यदि नैयायिकाः यदि वदन्ति चेत् तदा तत्र वायोरूपसमवाये सति रूपवत्वप्रतीतिः भवति। तदा वायोरूपवत्वप्रतीतिः तत्र भवति। यदि सर्वेषां समवायः एकः एव नित्यः एकः इत्युच्यते खलु। यदि रूपसमवायः तदा स्पर्शसमवायः अपि भवेत्। रूपप्रतियोगिकः समवायः यदा पृथिवी अप्सु तदा वायुः अपि भवितुं शक्यते। यदा वायुः विद्यमानः समवायः रूपः भवेत्। तेन वायोः रूपवत्ता प्रतीतिः स्यात् इति तेषां वादः। एतत् अग्रिमपङ्क्त्यां वर्तते। स्वरूपसम्बन्धेन सिद्धसाधनम् अर्थान्तरम्। ते वदन्ति अस्माभिः तेषां सम्बन्धः गुणक्रियाविशिष्टसम्बन्धः स्वरूपसम्बन्धेन साधितं नासीत्। अस्माभिः साधितमेव पुनः समवायसम्बन्धेन भवान् साधितुम् इच्छति चेत् सिद्धसाधनदोषः भवति इति तेषाम्। अन्यथा समवायं साधयितुं प्रवृत्तः
स्वरूपसम्बन्धः एव साधयति चेत् अर्थान्तरं वा भवति। अतः तत्र अर्धान्तरदोषः अपि भवति। यद्वा समवायं प्राप्येन स्वरूपसम्बन्धस्य सिद्धिः तत्र साध्यते चेत् अर्थान्तरं भवति इति दोषः वर्तते इति मीमांसकानां वादः। न च समवायस्य एकत्वे वायौ रूपवत्ता बुद्धिप्रसङ्गः। तत्र रूपसमवायसत्त्वेपि रूपाभावात् न च एवम् अभावस्यापि वैशिष्ट्यं सम्बन्धान्तरं सिद्ध्येदिति वाच्यम्। एतावत्पर्यन्तं तत्र रूपसमवायसत्त्वेपि रूपाभावात् एतत्पर्यन्तमेव वर्तते। सर्वेषां समवायः एकः एव चेत् यदा रूपसमवायः तदा स्पर्शसमवायः अपि रूप स्पर्शादिकं वर्तते खलु। स्पर्शसमवायः अपि स्वीकर्तुं शक्यते। रूपप्रतियोगिनः समवायः यदा पृथिवी अपो तेजस् स्वीक्रियते तदा वायुः अपि स्वीकर्तुं शक्यते खलु। इत्युक्ते वायुविद्यमानः समवायः यदि रूपः भवेत् वायुरूपवत्ता प्रतीतिः स्यात् खलु इति तेषां वादः। तथा नैयायिकैः किमुक्तं समवायस्य एकत्वे वायोरूपवत्ता बुद्धिप्रसङ्गः न। किमर्थं नास्ति इत्युक्ते तत्र समवायसत्त्वेपि रूपाभावात् रूपम् इति नास्ति खलु। तत्र रूपः न भवेत्। रूपप्रतियोगिकः समवायः यदि वर्तते तदा समवायः रूपः भवेत् इति वक्तुं शक्यते। किन्तु यद्यपि स्वीक्रियते वायोरूप समवायसम्बन्धः किन्तु रूपमेव नास्ति खलु। अतः सम्बन्धमात्रं न पर्याप्तं भवति। न च समवायस्य एकत्वे वायुरूपवत्ता बुद्धिप्रसङ्गः। सम्बन्धमात्रमेव पर्याप्तम् इति नास्ति, सम्बन्धी अपि अपेक्षते। वायुः यदा रूपसमवायः किन्तु रूपं नास्ति इति कारणात् एव अस्माकं रूपः न प्रतीयते। समवायस्य एकत्वात् रूपसमवायः प्रतीतिस्तु विषयम् अपेक्षते खलु। विषयाभावात् तत्र रूपवत्ता न प्रतीयते। रूपाभावात् तत्र रूपवत्ता प्रतीतिः न इति। तदेव न चैवम् अभावस्यापि वैशिष्ट्यं सम्बन्धान्तरं सिद्ध्येत् इति वाच्यम्। एतत् ह्यस्तनचर्चाविषये अस्माभिः चिन्तितमेव अस्ति। यदा वैशिष्ट्यावगाहि ज्ञानमिति एतावत्पर्यन्तम् उक्तं समवायसम्बन्धे स्वीक्रियते तथैव अभावेपि स्वीकर्तुं शक्यते खलु। वैशिष्ट्यं सम्बन्धान्तरं सिद्ध्येत् इति अभावस्यापि इत्युक्ते तस्य नित्यत्वे भूतले घटानयनानन्तरमपि घटाभावबुद्धिप्रसङ्गात् घटाभावस्य तत्र सत्त्वात् तस्य च नित्यत्वात् इति तेषां वादः। तथा एवं घटाभाववत् भूतलम् इत्याकारकविशिष्टबुद्धिः इति वयं चिन्तयामः। घटाभाववत् भूतलम् विशेषणविशेषसम्बन्धविषयः विशिष्टबुद्धित्वात् इति अनुमानं भवति। वैशिष्ट्यसम्बन्धान्तरं भूतलादौ वैशिष्ट्यम् अतिरिक्तपदार्थरूपं सिद्ध्यति। अभाव अधिकरणयोः अतिरिक्तपदार्थात्मकवैशिष्ट्यं तस्य नित्यत्वे यदि नित्यत्वम् अङ्गीकुर्मः किं भवति। भूतले घट आनयनानन्तरमपि घटाभावबुद्धिप्रसङ्गात् घटाभाववत् भूतलम् इति प्रतीतिप्रसङ्गः स्यात्। यतः घटाभावभूतलयोः यः वैशिष्ट्यसम्बन्धः तस्य नित्यत्वं वर्तते। यदा अस्माभिः समवाये नित्यत्वम् उक्तं तत्र वैशिष्ट्यसम्बन्धे तदा नित्यत्वम् अत्रापि स्यात् चेत् यदा घटाभावः वर्तते तत् नित्यं स्यात् तस्य नाशः न स्यात् तदा घटानयनानन्तरमपि तत्र घटाभावः प्रतीयेत तावदापद्यते खलु तत्र। अतः यदि तत्र नित्यत्वं न स्वीक्रियते अन्यथा न स्वीक्रियते तदा घटानयनदशायां घटवति भूतले घटाभावस्य घट अत्यन्ताभावस्य सत्त्वात् तस्य च नित्यत्वात् घट अत्यन्ताभावस्य नित्यत्वात् घटानयने सत्यपि तत्र घटाभावस्य प्रतीत्यापत्तेः दुर्वारं भवति। यतः घटानयने सत्यपि घटाभावस्य नाश अभावात्। अन्यथा किं भवति। यदि घट अत्यन्ताभावः नित्यः स्यात् देशान्तरेपि घटशून्यदेशेपि तत् प्रतीतिः घटाभाववत् भूतलम् इति प्रतीतिः न स्यात्। घट अत्यन्त अभावः नित्यः भवेत् यदि भवान् वदति। अन्यथा देशान्तरेपि
यत्र घटः वर्तते तत्रापि घटाभावः एव दृश्यते खलु। तत् प्रतीतिः देशान्तरेपि तत् प्रतीतिर्न स्यात् वैशिष्ट्यस्य च तत्र सत्त्वं तत्र वैशिष्ट्यावगाहि वर्तते का इति कारणात् तत्रापि देशान्तरेपि तत्र प्रतीतिः घटाभाववत् भूतलम् इति प्रतीतिः न स्यात् इति तत्र उक्तमस्ति। वैशिष्ट्यस्य घटाभावस्य नित्यत्वेन तस्य सम्बन्धस्य नित्यत्व अभ्युपगमेन तत्र भूतले विद्यमानत्व घटाभावबुद्धिः आपद्यते इति। मम तु तत्र मम तु इत्युक्ते अस्माकं नैयायिकानां मते घटे आमघटे पाकरक्तता प्रसाय यदि पाकः भवति श्यामरूपः घटः रक्तवर्णः परिवर्तते खलु। श्यामरूपस्य नष्टत्वात् न तद्वत्ता बुद्धिः श्यामरूपं नष्टम् आसीत् रक्तघटः तत्र प्रतीक्षितम् आसीत् तदा किं भवति श्यामरूपस्य आमसामयिककृष्णरूपस्य नष्टत्वात् न तद्वत्ता बुद्धिः श्यामः घटः इति लौकिकप्रत्यक्षम् अस्माकं मते न सम्भवति। यतः प्रकृते श्यामप्रतियोगिकत्व विशिष्टसमवाय अनियोगिकत्वस्य रक्तघटे अभावात् न श्यामवत्ता बुद्धिः तत्र प्रतिष्ठते। वैशिष्ट्यस्य नित्यत्वे तु अनन्तवैशिष्ट्यकल्पने तत्रैव गौरवं वैशिष्ट्यस्य नित्यत्वेत्वानन्त अनन्तवैशिष्ट्यकल्पने तत्रैव गौरवं। यदि वैशिष्ट्यस्य अनित्यत्वे ध्वंसप्रागभाव अन्यतर प्रतियोगित्व अंगीकारपक्षे अनन्तवैशिष्ट्यकल्पने उत्पत्ति विनाश प्रयुक्त संख्या वैशिष्ट्यकल्पने अस्माकं गौरवमेव भवति। अतः इत्थञ्च तत्तत्कालीनं तत्तद्भूतलादिकं तत्तदभावानां सम्बन्धः तत्तत्कालीनम् इत्थं च एवं विधानेन तत्तत्कालीनं यस्मिन् काले यत्र भूतलादौ घटः नास्ति तत्र घटाभाववत् भूतलम् इति ज्ञानं तत्कालीनं भवति। तत्तद्भूतलादिकम् इत्युक्ते यत्र भूतले घटाभावबुद्धिः तद्भूतलादिकं तत्तदभावानां यस्य अभावस्य बुद्धिः तस्य अभावस्य सम्बन्धः अधिकरणात्मकः एव स्वरूपसम्बन्धः एव स्वीकर्तुं शक्यते। अत्र समवायः अभावे विशिष्टबुद्धिः वैशिष्ट्यबुद्धिः अत्र अभावेन सिद्ध्यति केवलं समवाये एव सिद्ध्यति इति नैयायिकानां वादः। धन्यवादाः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।